श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अथ एकादशं वैश्वदेवाधिकरणम्। अस्य अधिकरणस्य पूर्वाधिकरणेन संगतिः नोच्यते, किन्तु सप्तमाधिकरणेन सह संगतिः निरूप्यते। सप्तमम् अधिकरणं किमस्ति? आग्नेयाधिकरणम्। आग्नेय शब्दस्य गुणसमर्पकत्वं वा कर्म नामधेयत्वं वा इति विचारः कृतः। गुणसमर्पकत्वमेव न कर्म नामधेयत्वम् इति निरूपितं च। अधुना तेन अधिकरणेन सह अस्य अधिकरणस्य संगतिः वक्तव्या चेत् आपवादिकी संगतिः, अर्थात् अत्र वैश्वदेव शब्दस्य कर्म नामधेयत्वं तत्प्रख्यशास्त्रात् निरूप्यते। अतः तेन अधिकरणेन सह अस्य अधिकरणस्य आपवादिकी संगतिः वर्तते। तर्हि मध्ये विद्यमानानि अधिकरणानि किमर्थानि इत्युक्ते प्रसंगात् परिहिरादि शब्दानां प्रोक्षणी इत्यादि शब्दानां अर्थः कः इति निरूपणं मध्ये प्रसंगात् कृतम्। अतः यत् प्रसंगेन यदागतं तत् समाप्तौ तद्बुद्धिस्थं जायते इति कश्चन नियमः उच्यते। मध्ये प्रसंगात् कश्चन विचारः कृतः, सः प्रासंगिकः विचारः समाप्तः चेत् पूर्वप्रवृत्तः विषयः पुनः स्मर्यते इति अस्य नियमस्य अर्थः। तथा च नियमानुसारेण अधुना प्रसंगादागतान् विषयान् निरूप्य पूर्वप्रवृत्तस्य विचारस्य अग्रे विचारः क्रियते, नयनं क्रियते इति अधुना सप्तमाधिकरणेन सह अस्य अधिकरणस्य आपवादिकी संगतिः वर्तते। तदपवादः अत्र निरूप्यते इत्यर्थः। अस्मिन् अधिकरणे 4 श्लोकाः वर्तन्ते। चातुर्मास्याद्य पर्वप्रोक्ताग्नेयाद्यष्टकान्तिके वैश्वदेवेति शब्दोक्तः गुणसंघस्य नाम वा नामत्वे रूपराहित्यात् अविधिर्गुणता ततः अज्ञादिभिर्विकल्प्यन्ते विश्वे देवास्तु सप्तसु अनूद्याष्टौ यजेतेति तत्संघे नाम वर्णितम् अविधित्वेऽप्यर्थवत् स्यात् नाम प्राक्प्रवणादिषु इज्जन्ते अत्र यजन्ते वा विश्वे देवा इतीदृशी निरुक्तिर्न विकल्पः स्यात् उत्पत्त्युत्पन्नशिष्टतः। एतेषाम् अर्थाः निरूप्यन्ते। चातुर्मास्य यागस्य 4 पर्वाणि। वैश्वदेवः, वरुणप्रघासः, साकमेधः, शुणासीरीयश्चेति। तेषु प्रथमे पर्वणि वैश्वदेव पर्वणि 8 यागाः विहिताः। तत्र यागानां विधायकवाक्यानि लिखितानि वर्तन्ते। आग्नेयमष्टाकपालं निर्वपति सौम्यं चरुगुं सावित्रं 12 कपालं सारस्वतं चरुं पौष्णं चरुं मारुतगुं 7 कपालं वैश्वदेवी मामिक्षां द्यावा पृथिव्यमेककपालम् इति वर्तते। अष्टानां विधायकवाक्यानि इति पर्यन्तं वाक्यानाम् उल्लेखः। तेषाम् अष्टानां यागानां सन्निधौ इदम् आम्नायते। पश्यन्तु, एतानि वाक्यानि यागविधायकानि इत्यत्र संशयः एव न वर्तते। अग्रे यद्वाक्यं वर्तते वैश्वदेवेन यजेत इति वाक्यं।
तदेव अत्र उल्लिखितं सन्निधौ इदम् आम्नायते एतेषाम् अष्टानां यागानां सन्निधौ इदम् आम्नायते वैश्वदेवेन यजेता इति इदमेव वाक्यम् अधुना विषयवाक्यं वर्तते तत्र आग्नेयादीन् यागान् यजेत इत्यनूद्य वैश्वदेव शब्देन देवतारूपः गुणः तेषु विधीयते इति पूर्वपक्षः पश्यन्तु वैश्वदेवेन यजेत इति वाक्यम् अस्ति अस्मिन् वाक्ये किं विधीयते वैश्वदेव शब्देन अष्टानां यागानाम् अनुवादः क्रियते वा अथवा पूर्वविहित यागेषु देवता विधानं क्रियते वा इति संशयः अर्थात एतेषाम् अष्टानां वैश्वदेव इति संज्ञा वा कर्म नामधेयं वा अथवा अष्टसु यागेषु देवता विधायकं वा इति संशयः सम्यक् संशयः गृहीतः वा गृहीतः अधुना पूर्वपक्षः तत्र कः पूर्वपक्षः तत्र आग्नेयादीन् अष्टौ यागान् यजेत इत्यनूद्य वैश्वदेवेन यजेत इत्यत्र यज् धातुना एते अष्टौ यागाः अनुद्यन्ते एवम् अनुद्य वैश्वदेव शब्देन देवतारूपगुणः तेषु अष्टसु यागेषु विधीयते इति पूर्वपक्षः तदानीं कश्चन प्रश्नः भवेत् अत्र अष्टसु यागेषु सप्तमः यः यागः अस्ति तत्र तस्मिन् सप्तमे यागे विश्वे देवाः पूर्वमेव देवतारूपेण विहिताः वर्तन्ते तर्हि किमर्थम् अत्र पुनः विधानम् इति प्रश्नः पश्यन्तु यद्यपि वैश्वदेवी आमिक्षायां विश्वे देवाः प्राप्ताः तथापि अन्येषु सप्तसु यागेषु आग्नेयादिषु सप्तसु यागेषु अप्राप्तत्वात् विधीयन्ते अर्थः अवगतः वा पङ्क्त्यर्थः अवगतः सम्यक् तेषु अपि तर्हि अग्रिमः प्रश्नः भवेत् समीचीनम् उक्तं सप्तमे यागे विश्वे देवाः देवतारूपेण पूर्वमेव प्राप्ताः अतः तत्र अनेन वाक्येन पुनर्विधानं नापेक्षते अतः तदतिरिक्तेषु सप्तसु यागेषु अनेन वाक्येन देवता विधानम् इति सम्यक् उक्तं परन्तु तत्र पूर्वमेव अन्याः देवताः वर्तन्ते उदाहरणतया प्रथमवाक्ये आग्नेयमष्टाकपालनिर्वपति इति वाक्यं तत्र आग्नेयपदेनैव देवता अवगता वर्तते आग्नेयः इत्युक्तौ अग्निसम्बन्धि द्रव्यम् इत्यर्थः तर्हि देवता सम्बन्धः अवगतः इत्युक्ते तत्र देवता अवगता इत्येव अर्थः तर्हि तत्र अन्या काचन देवता पूर्वमेव विहिता चेत् अनेन वाक्येन किमर्थं पुनः देवता विधानम् इति प्रश्नः भवति तं प्रश्नम् अनूद्य पूर्वपक्षी खण्डयति यद्यपि वैश्वदेव्यामिक्षायाम् अग्रे तेषु अपि अज्ञादिदेवताः सन्ति इति चेत् तर्हि गत्यभावात् तेषु देवता विकल्प्यन्ताम् अर्थात् प्रथम यागे अग्निः अपि देवता एवं अनेन वाक्येन विहिता या देवता सापि देवता इति विकल्पेन भवतु यथा वा उपांशु यागे विष्णुः प्रजापतिः इत्येवं रूपेण देवतायाः विकल्पः अङ्गीकृतः तद्वत् अत्रापि अस्तु इति पूर्वपक्षी कथयति तर्हि गत्यभावात् तेषु देवताः विकल्प्यन्ताम् कुतः एवम् उच्यते गत्यन्तराभावात् इत्यपि उच्यते का गतिर्नास्ति अत्र अन्या गतिर्नास्ति वा इति चेत् नास्ति कुतः सिद्धान्तानुसारेण वैश्वदेव शब्दस्य कर्मनामधेयत्वे तस्य किमपि नूतनं प्रयोजनम् उक्तं किमपि न स्यात् वैयर्थ्यमेव अन्ततो गत्वा वैयर्थ्यम् इति मुखात् नोच्यते तदपेक्षया अनुवादः इत्युच्यते
तावदेव, किमपि न विधीयते किल। अतः अनुवादः इत्युच्यते। तर्हि नामधेयत्वपक्षे इदं वाक्यं व्यर्थं स्यात्। अतः अन्या गतिर्नास्ति अस्य वाक्यस्य सार्थक्य संपादनाय। तस्मात् किं वक्तव्यमस्ति, अत्र विकल्पः अपि सह्यते इति वक्तव्यम् इति पूर्वपक्षी कथयति। पश्यन्तु, नामधेयत्वे तु नाममात्रस्य अभिधेयत्वात् द्रव्यदेवतयोः अभावेन यागस्य अत्र स्वरूप असंभवात् श्रूयमानः विधिः अनर्थकः स्यात्। अत्र अन्यां काञ्चित् युक्तिं वदति। वैश्वदेवेन यजेत इत्यत्र वैश्वदेव शब्दस्य कर्मनामधेयत्वे इदं कर्मान्तरं स्यात्। अर्थात् यथा वा अत्र आज्ञेयादि वाक्यैः भिन्नं भिन्नं कर्म विधीयते, तद्वत् अनेन वैश्वदेवेन यजेत इति वाक्येनापि नवमं किञ्चित् कर्म विधीयते इति भवेत्। तदानीं कः क्लेशः इत्युक्ते, अनेन वाक्येन विधीयमाने कर्मणि द्रव्यलाभः वा देवतालाभः वा न संभवति इति क्लेशः भवेत्। अतः किं वक्तव्यं, गत्यन्तराभावात् अत्र देवता विधानम् अङ्गीक्रियते इति पक्षं वदति। वाक्यम् अहं पठामि। नामधेयत्वे तु नाममात्रस्य अभिधेयत्वात्, अत्र अस्मिन् वाक्ये केवलं वैश्वदेवेन यजेत इत्यत्र नाममात्रं वर्तते। वैश्वदेवेन पुरोडाशेन यजेत इति किमपि द्रव्यनिर्देशः वा देवतानिर्देशः वा नास्ति। तस्मात् नाममात्रस्य अभिधेयत्वात् द्रव्यदेवतयोः अभावेन यागस्य अत्र स्वरूप असंभवात् श्रूयमानः विधिः, यजेत इत्यत्र विद्यमान विधिः निरर्थकः स्यात्। वैश्वदेव शब्दस्यापि वैयर्थ्यं कदा, अष्टानां नामधेयत्वे तस्य वैयर्थ्यं वर्तते। एवम् अत्र वैश्वदेवेन यजेत इत्यत्र नूतनं किञ्चित् कर्म विधीयते इत्यङ्गीक्रियते चेत् तदानीं रूपलाभो न स्यादिति कृत्वा यजेत इति वाक्यस्य इति विधेः वैयर्थ्यापत्तेः। अतः श्रूयमान विधिः अनर्थकः स्यात्। तस्मात् गुणविधिः इति प्राप्ते। एतावत्पर्यन्तं पूर्वपक्षः। पूर्वपक्षः सम्यक् गृहीतः वा? श्रूयते वा? सम्यक्। इतः सिद्धान्तः आरभ्यते। ब्रूमः इति उत्पत्तिवाक्यैः विहितान् आज्ञेयादीन् अष्टौ यागान् यजेत इत्यनूद्य अष्टानां संघे वैश्वदेव शब्दः नामत्वेन उपवर्ण्यते। पश्यन्तु, अत्र नूतनं कर्म विधीयते इति न अर्थः। आज्ञेयमष्टाकपालं निर्वपति इत्यारभ्य द्यावा पृथिव्यमेककपालम् इति पर्यन्तं ये अष्टौ यागाः विहिताः ते अत्र अनूद्यन्ते वैश्वदेवेन यजेत इत्यत्र विद्यमान यज् धातुना। यथा वा दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र, अथवा यदेवं विद्वान् पौर्णमासी यजते इत्यत्र यज् धातुना पौर्णमासी काले अनुष्ठीयमानाः यागाः अनुद्यन्ते इत्युक्तं। तद्वत् अत्र यजेत इत्यत्र वैश्वदेवेन यजेत इत्यत्र विद्यमान यज् धातुना एते अष्टौ यागाः अनुद्यन्ते। अनूद्य तेषां संघे, अष्टानां यागानां कश्चन समुदायः भवति किल, स एव एतेषां संघः इत्युच्यते। तादृशस्य समूहस्य संज्ञा किमिति, वैश्वदेव इति संज्ञा, अष्टानां यागानां संज्ञा, न तु एकस्य कर्मणः। सम्यक् अर्थः गृहीतः वा? उत्पत्तिवाक्यैः विहितान् आज्ञेयादीन् अष्टौ यागान् यजेत इत्यनूद्य अष्टानां संघे वैश्वदेव शब्दः नामत्वेन उपवर्ण्यते। न च विधित्व असंभवे अपि
नाम नाम नामोपदेश वैयर्थ्यम्। पश्यन्तु, तदानीं कश्चन प्रश्नः भवेत्, अत्र यजेत इत्यस्य वैयर्थ्यं तु तथैव अस्ति अधुनापि। वैश्वदेवेन यजेत इत्यत्र यजेत इत्यत्र विद्यमान विधेः वैयर्थ्यं वर्तते। कुतः? अनेन किमपि न विधीयते किल। स्पष्टं श्रूयते यजेत इत्यत्र विधिः, परन्तु विधेः व्यापारः कोऽपि नास्ति, अज्ञात ज्ञापकत्वं किमपि नास्ति। अधुना वैश्वदेव शब्दस्य किञ्चित् प्रयोजनम् उक्तं, तावदेव नामधेयम् इत्युक्तं। तस्यापि प्रयोजनमिति एतावता किं नोक्तं, किमपि प्रयोजनं न निरूपितं। तर्हि वैयर्थ्यं वर्तते इति चेत् सिद्धान्ती कथयति तथा नास्ति, प्रयोजनं वर्तते। किं प्रयोजनम्? आदौ प्रयोजनम् अस्ति इति निरूपयति। न च विधित्व असंभवे अपि नामोपदेश वैयर्थ्यं, कुतः अन्यत्र प्रयोजनं वर्तते, तत् किमिति निरूपयति। प्राचीन प्रवणे वैश्वदेवेन यजेत इत्यादिषु वैश्वदेव शब्देन वैश्वदेव शब्देन एकेनैव अष्टानां संघस्य व्यवहर्तव्यत्वात्। किञ्चित् वाक्यमस्ति, प्राचीन प्रवणे वैश्वदेवेन यजेत इति वाक्यं। प्राचीन प्रवणं नाम यत्र भूमिः प्राचीन देशे निम्नः भवति, एवं प्रतीच्यां किञ्चित् उन्नतं भवति, तादृशस्थलस्य प्राचीन प्रवण इति संज्ञा वर्तते। तादृशस्थले वैश्वदेवेन यजेत इति वर्तते। तत्र वैश्वदेव शब्देन कः यागः उच्यते इति चेत् एते अष्टौ यागाः एव उच्यन्ते। यदि अत्र वैश्वदेवेन यजेत इत्यनेन वाक्येन अष्टानां संज्ञा नोच्यते, तर्हि प्राचीन प्रवणे वैश्वदेवेन यजेत इत्यत्र अष्टानां यागानां प्राप्तिरेव न स्यात्। तर्हि अत्र नामधेय स्वीकारे प्रयोजनं वर्तते। प्रयोजनं सम्यक् अवगतं वा किमिति? अवगतम्। प्राचीन प्रवणे वैश्वदेवेन यजेत इत्यादिषु वैश्वदेव शब्देन एकेनैव अष्टानां संघस्य व्यवहर्तव्यत्वात्। अधुना अन्यः कश्चन प्रश्नः, नामधेयमिति अङ्गीकुर्मः, परन्तु तत्र प्रवृत्तिनिमित्तं किं, कथम् इदं नाम एतेषां संगच्छते इति चेत् तत्र वदति, नाम प्रवृत्तिनिमित्तभूता निरुक्तिः द्विधा वक्तुं शक्या। कथम्? आमिक्षायागे विश्वेषां देवानां युज्यमानतया तत्सहचरितार्थानां सर्वेषां छत्रिण्यादेन वैश्वदेवत्वम्। पश्यन्तु, द्विधा निरुक्तिः वक्तुं शक्या इत्युक्ता किल। तत्र एका रीतिः प्रदर्शिता। अष्टसु यागेषु सप्तमे यागे विश्वे देवाः देवताः, विश्वे देवाः देवता, तर्हि तदादाय अष्टानामपि वैश्वदेव इति संज्ञा भवितुमर्हति। तदानीं कश्चन प्रश्नः भवेत्, अष्टसु यागेषु एकस्मिन्नेव यागे किल उक्ता देवता वर्तते, अन्येषु तु न वर्तते, तर्हि कथं तस्य संघस्य समूहस्य वैश्वदेव इति नाम उपपद्यते इति चेत् तदर्थं वदति छत्रिण्यायेन। कोऽयं छत्रिण्यायः अग्रे निरूपयिष्यते, अस्माभिरपि ज्ञातुं शक्यते। पश्यन्तु, वीथ्यां 5 जनाः गच्छन्ति, तेषु द्वित्राः छत्रं धृत्वा गच्छन्ति। वयम् उपरितः तान् पश्यामः, दृष्ट्वा एवं कदाचित् व्यवहरामः, छत्रिणः यान्ति। छत्रिणः इति पदस्य अर्थः ज्ञायते वा? छत्रिं ये धृतवन्तः ते सर्वे गच्छन्ति इति वदामः। वस्तुगत्या तत्र सर्वेपि छत्रिणः वर्तन्ते वा
अथवा विद्यमानेषु द्वित्राः एव छद्रिणः वर्तन्ते वा? द्वित्राः एव वर्तन्ते। अथापि वयं किं ब्रूमः, किं व्यवहरामः? छत्रिणः गच्छन्ति इति तं समूहं वदामः। किमर्थं तथा वदामः? समूहे कैश्चित् छत्रं धृतमपि समूहे तादृश छत्री छत्रिं ये धृतवन्तः तैः घटितः सः समूहः अस्ति इति कृत्वा तं समूहं छत्री समूहः इति व्यवहारः क्रियते। एवं लोके व्यवहारः दृश्यते किल? तद्वत् अत्रापि अष्टानां यागानां समूहे क्वचित् विश्वे देवाः वर्तन्ते चेदपि तस्य समूहस्य तां निरुक्तिम् आदाय वैश्वदेव इति नामधेयत्वं युज्यते इति एका रीतिः। रीतिः का अस्ति इति सम्यक् अवगता वा? छत्रिन्यायः तदादाय कथं वा अत्र प्रवृत्तिनिमित्तं सम्पादितम् इति सम्यक् ज्ञातं वा? अवगतम्। एका रीतिः उक्ता। अहं पुनः एकं तद् वदामि एकवारम्। आमिक्षायागे विश्वेषां देवानां युज्यमानतया तत्सहचरितार्थानां सर्वेषां छत्रिन्यायेन वैश्वदेवत्वम् इति एकः प्रकारः। अथवा विश्वे देवाः अष्टानां कर्तारः इति वैश्वदेवत्वम्। वेदे अग्रे वाक्यं वर्तते, यद्विश्वे देवाः समयजन्त तद्वै ईश्वदेवस्य वैश्वदेवत्वम् इति वर्तते। एतान् यागान् विश्वे देवाः अनुष्ठितवन्तः इति वेदे श्रूयते। तर्हि एतेषां वैश्वदेवत्वं युज्यते। कथं? विश्वे देवैः अनुष्ठितत्वात् इति एषापि किं रीतिः युज्यते इति द्वितीया रीतिः प्रदर्शिता। अथवा विश्वे देवाः अष्टानां यागानां कर्तारः इति वैश्वदेवत्वम्। तथा च ब्राह्मणं यद्विश्वे देवाः समयजन्त तत् वैश्वदेवस्य तद्वै ईश्वदेवस्य वैश्वदेवत्वम्। वैश्वदेवयागस्य वैश्वदेवत्वं कथम् इति वेदवाक्यम् आदाय एव निरूपणं कृतम्। एतावता कथं नामधेयत्वं युज्यते इति निरूपितम्। पूर्वपक्षस्य खण्डनं क्रियते। पूर्वपक्षिणा किम् उक्तं? देवतायाः विकल्पः, अर्थात् वैश्वदेवशब्देन देवताविधानं क्रियते, विकल्पेन देवतायाः यागे एव अन्वयः इत्युक्तं किल? तद् न सङ्गच्छते। कुतः? पश्यन्तु, देवता विकल्पस्तु समानबलत्वाभावात् न युज्यते। समानबलत्वं चेत् तदानीं विकल्पः युज्यते। अत्र तु तथा नास्ति। कुतः? आग्नेयमष्टाकपालनिर्वपति इत्यत्र आग्नेय इति शब्देन अग्निदेवता लब्धा, अर्थात् उत्पत्तिशिष्टा देवता सा। वैश्वदेवेन यजेत इत्यत्र तु विधीयमाना देवता पूर्वपक्षानुसारेण उत्पन्नशिष्टा। तर्हि अत्र समबलत्वम् अस्ति वा अथवा दौर्बल्यं वर्तते वा? दौर्बल्यमेव वर्तते। अतः विकल्पः न युज्यते। அந்த அது எப்படின்றது கொஞ்சம், அதாவது உற்பன்ன சிஷ்ட உற்பத்தி சிஷ்டம் தெரியும், அது அந்த விஷயம் இல்ல. எப்படி ஆக்னேயாதிகள் உற்பன்ன சிஷ்டமாகவும் இந்த வைஷ்ணவ உற்பத்தி சிஷ்டமாகவும் ஆச்சுன்றது மட்டும். आग्नेयम् अष्टाकपालन् निर्वपति इति वाक्यं कर्मणः उत्पत्ति वाक्यं। तस्मिन् वाक्ये आग्नेय शब्देन अग्निदेवतायाः प्राप्तिः। अस्मिन् कर्मणि पश्यन्तु, आग्नेय शब्दस्य अर्थः कः? अग्निदेवता सम्बद्धं द्रव्यमर्थः। तेन किम् अवगम्यते? अग्निदेवतायाः सम्बन्धः अवगम्यते। अग्निः देवता अस्मिन् कर्मणि इति अवगम्यते। तथा च अग्निदेवतायाः प्राप्तिः उत्पत्तिवाक्ये एव अवगम्यते। अयं विषयः सम्यक् गृहीतः वा? ततः परम् अनेन वाक्येन पूर्वपक्षिणा किम् उक्तं?
एतान् यागान् अनुद्य वैश्वदेव शब्देन सर्वत्र विश्वे देवाः विधीयन्ते वा एका देवता इति स्वीकुर्मः चेत् विधीयते इति उक्तं विकल्पेन इति कथं संगच्छते वैश्वदेव शब्देन वाक्येन देवता विधानं कदा क्रियते कर्मणः उत्पत्त्यनन्तरं कर्मणः उत्पत्तिवेलायामेव अन्या देवता तस्मिन् कर्मणि सम्बद्धा इति ज्ञाता तथा च एकं वाक्यं स्वीकृत्य अधुना विचारं कुर्मः आग्नेयवाक्ये अग्निदेवता तु पूर्वमेव उत्पत्तिशिष्टा अस्ति वैश्वदेवेन यजेत इति वाक्येन विधीयमाना देवता तु उत्पन्नशिष्टा अस्ति तर्हि समबलत्वं नास्ति இன்னொரு சம்சயம் இந்த வைஸ்வதேவேன யஜேத அப்படிங்கிற வாக்கியத்தை உற்பத்தி சிஷ்டமா வச்சு இது அதை அனுவாதம் பண்ணி தேவதா சொல்ற வாக்கியம்னு வச்சுக்க முடியாது இப்படி மாத்தி उत्पत्ति वाक्यम् इति வைஸ்வதேவேன யஜேதி கர்மணா அஷ்டானாம் யாகானாம் உற்பத்தி வாக்கியம் नूतनं कर्म इति वा अष्टानां यागानाम् उत्पत्ति वाक्यमिति तर्हि पश्यन्तु आग्नेयादियागं गुणविधायकमिति च सम्यक् तदानीं किं भवति एकस्य वाक्यस्य सार्थक्य सम्पादनाय अष्टानां वाक्यानां वैयर्थ्यं सम्पादनीयम् इति भवति पश्यन्तु वैश्वदेवेन यजेत इति वाक्यम् अष्टानां यागानाम् उत्पत्तिवाक्यम् इति चिन्तयतु तथा वक्तुमेव न शक्यते एकस्य यागस्य उत्पत्तिवाक्यम् इति वक्तुं शक्यते कुतः अष्टौ यागाः ये उक्ताः तत्र भिन्नदेवताकाः सर्वे यागाः तेषां सर्वेषाम् इदम् एकं वाक्यं कथम् उत्पत्तिवाक्यं भवितुम् अर्हति वैश्वदेवेन यजेत इति तथा भवतीति अङ्गीकुर्मः भवति चेत् किम् इति चिन्तयतु वैश्वदेवेन यजेत इत्यत्र उत्पत्तिवाक्यम् इति अङ्गीकुर्मः चेत् तत्र विश्वे देवाः देवताः भवन्ति ततः परम् आग्नेयादिवाक्येषु देवताविधानं नैव वक्तुं शक्यते तानि वाक्यानि सर्वाणि उत्पन्नशिष्टानि भवन्ति तदानीं तेषां सर्वेषां वैयर्थ्यं स्यात् दर्शपूर्णमासौ तदा एव क्रियते दर्शपूर्णमासाभ्यां सर्गकामो इति वाक्येन उत्पत्तिवाक्यं कृत्वा अनन्तरम् आग्नेयादिवाक्यानां तत्र तत्र एव यदाग्नेयादिवाक्यानां तथा नास्ति तत् पूर्वपक्षे आग्नेयादिवाक्यानामेव उत्पत्तिवाक्यत्वम् अङ्गीकृतम् उत्पत्तिविधित्वं तत्रैव एकैकस्यापि कर्मणः यदा आग्नेयो अष्टाकपालः इति वाक्यं वर्तते किल तदेव उत्पत्तिवाक्यम् अनन्तरम् अग्निशोमीयस्य पृथक् पृथक् वाक्यम् अङ्गीकृतम् दर्शपूर्णमासाभ्याम् इति वाक्येन तु फलसम्बन्धः अङ्गीकृतः तथास्ति अधुना प्रश्नस्य उत्तरं लब्धं वा आदिकेशव सिद्धान्तः समाप्तः किल अज्ञादयः उत्पत्तिशिष्टत्वात् प्रबलाः विश्वे देवाः उत्पन्नशिष्टत्वात् दुर्बलाः बहुवचन प्रयोगः एव वर्तते विश्वे देवाः उत्पत्तिशिष्टाः इति तस्मात् वैश्वदेव शब्दः कर्मनामधेयम् इति एतावता अत्र सिद्धान्तः समापितः श्लोकाः पठ्यन्ते चातुर्मास्य आद्य पर्व प्रोक्त आग्नेयादि अष्टक अंतिके समीपे इत्यर्थः अर्थात चातुर्मास्ये आद्ये पर्वणि आग्नेयादि अष्टयाग विधायक वाक्यानि पठितानि तस्य अंतिके समीपे अन्यत् किञ्चित् वाक्यं वैश्वदेवेन यजेत इति वाक्यं पठितं तदेव अत्र अंतिके इति पर्यन्तम् उक्तम् वैश्वदेवेति शब्दोक्तः गुणः संघस्य नाम वा इति संशयः तत्र समीपे पठित वाक्ये वैश्वदेव शब्दः गुणं विधत्ते अथवा संघस्य नाम वा इति संशयः प्रथमश्लोकः संशयबोधकः अस्ति नामत्वे रूपराहित्यात् अविधिः गुणता ततः पश्यन्तु नामत्वे कर्मनामधेयत्वे
नूतनं कर्म विधत्ते इति भवेत् तदानीं रूपराहित्यात् रूपसम्भवः रूपस्य सिद्धिर्न भवति अतः गुणता ततः गुणविधायकं भवति इदं वाक्यं तस्मात् ततः इति तस्मात् सार्थक्य संपादनार्थं वैयर्थ्य परिहारार्थं गुणता विधत्ते गुणं विधत्ते इत्यर्थः अज्ञादिभिः विकल्प्यन्ते विश्वे देवास्तु सप्तसु तदानीं किं भवति देवता विधानात् विकल्पः भवति इति उच्यते अज्ञादिभिः देवताभिः विकल्प्यन्ते विश्वे देवास्तु सप्तसु अत्र वाक्यं सम्यक् नास्ति मुद्रणं पुस्तके शोधनीयं सप्तसु विकल्प्यन्ते अनूद्य अष्टौ यजेतेति तत्संघे नाम वर्णितम् इति तृतीय श्लोके सिद्धान्तः आरभ्यते अष्टौ अनूद्य यजेत इति पदेन अष्टौ यागाः अनुद्यन्ते तत्संघे नाम वर्णितम् अविधित्वे तदानीं वैयर्थ्यं भवति किल इति चेत् तथा नास्ति अविधित्वे अपि अर्थवत् स्यात् नाम नाम अर्थवदेव भवति कथं प्राक् प्रवणादिषु तत्र वैश्वदेव शब्देन एते एव यागाः अनुद्यन्ते इति कृत्वा प्रयोजनं वर्तते प्राक् प्रवण तद्वाक्यमस्ति किल प्राचीन प्रवणे वैश्वदेवेन यजेत इत्यत्र अनन्तरं युज्यन्ते अत्र यजन्ते वा तत्र द्वेधा गतिः प्रवृत्तिनिमित्तं प्रदर्शितं किल तदुच्यते युज्यन्ते अत्र यजन्ते वा विश्वे देवाः इत्येतादृशी एका निरुक्तिः पश्यन्तु युज्यन्ते अत्र यजन्ते वा युज्यन्ते इत्युक्ते देवतोद्देशेन दीयते अष्टसु यागेषु एकत्र विश्वे देवाः देवताः भवन्ति अतः तासाम् उद्देशेन द्रव्यं दीयते तदेव युज्यन्ते इति पदेन उच्यते तथा च तया व्युत्पत्त्या कर्मनामधेयत्वम् इति युज्यन्ते इत्यनेन उक्तम् यजन्ते वा इत्यनेन किम् उच्यते ब्राह्मणवाक्यानुसारेण एते विश्वे देवाः एतान् यागान् अनुष्ठितवन्तः इति कृत्वा तथा वा शब्दनिरुक्तिः भवति इति युज्यन्ते अत्र यजन्ते वा विश्वे देवाः इत्येतादृशी निरुक्तिः न विकल्पः स्यात् कुतः उत्पत्त्युत्पन्नशिष्टतः समबलता नास्ति एकत्र उत्पत्तिशिष्टत्वम् अन्यत्र तु उत्पन्नशिष्टत्वम् इति प्राबल्य दौर्बल्य भावः अत्र वर्तते समबलता नास्ति इति कृत्वा एतावता अत्र भाट्टमतानुसारेण इदम् अधिकरणं निरूपितम् अत्र गुरुमतमाह गुणनामत्वसन्देहात् अप्रमाचोदनीति चेत् न उक्तन्यायेन संघस्य नामधेयत्वनिर्णयात् अत्र अप्रामाण्यमेव तेषां मते पूर्वपक्षिणा कथ्यते सर्वथा तथैव अस्ति अस्मिन् वाक्ये वैश्वदेवेन यजेत इत्यत्र गुणविधानं वा नामधेयत्वं वा इति निर्णयः एव नैव कर्तुं शक्यते इत्यस्ति तस्मात् एतादृशं वाक्यम् अप्रमाणं समग्रस्यापि समग्रायाः चोदनायाः अपि अप्रामाण्यम् इति पूर्वपक्षः नास्ति उक्तन्यायेन अत्र नामधेयत्वं युज्यते इति कृत्वा प्रामाण्यम् अस्ति इति सिद्धान्तः गुणनामत्व सन्देहात् अप्रमाचोदना वैश्वदेवेन यजेत इति चोदना अप्रमा इति चेत् चोदना अप्रमा इति पर्यन्तं पूर्वपक्षः न इति सिद्धान्तः कुतः उक्तन्यायेन संघस्य नामधेयत्वनिर्णयात् स्पष्टोऽर्थः अत्र विवरणं किमपि न दत्तम् एतावता इदम् अधिकरणं समाप्यते अग्रिमम् अधिकरणं वैश्वानराधिकरणं द्वादशम् अधिकरणम् आरचयति पूर्वाधिकरणेन अस्य अधिकरणस्य आपवादिकी संगतिः अर्थात् अत्र वैश्वानर शब्दस्य कर्म नामधेयत्वं नास्ति किं विधारकत्वमेव उच्यते निरूप्यते
इति कृत्वा पूर्वाधिकरणेन सह अस्य आपवादकी संगतिः वर्तते। पश्यन्तु, यद्वादश कपालेष्टेः वैश्वानर्या अनन्तरं श्रुतमष्टा कपालादि तद्गुणो नाम वा स्तुतिः अंतर्भावात् अष्टतादेः नामस्य द्रव्यं द्रव्यांतरे नो चेत् गुणस्तरिहि फलेत्वसौ वाक्यैकमुपसंहारात् विस्पष्टं तत्तु बाध्यते नाना गुणविधौ तस्मात् वंशद्वारांशि संस्तुतिः। पश्यन्तु, काम्येष्टिकाण्डे श्रूयते किं वैश्वानरं द्वादश कपालपेत् पुत्रे जाते यदष्टाकपालो भवति गायत्र्यैवैनं ब्रह्मवर्चसेन पुनाति यन्नव कपालस्त्रिवृतैवास्मिन् तेजो दधाति यद्दश कपालो विराजैवास्मिन् अन्नाद्यं दधाति यदेकादश कपालस्त्रिष्टुभैवास्मिन् इन्द्रियं दधाति यद्वादश कपालो जगत्यैवास्मिन् पशून् दधाति यस्मिन् जातयेतामिष्टिन् निर्वपति पूत एव तेजस्व्यन्नाद इन्द्रियावि पशुमान् भवति। दीर्घं वाक्यमिदम्। अत्र अष्टत्वादि संख्या सामान्यात् पुरोडाशादीनां गायत्र्यादि रूपत्व कल्पना कृता। एतेषु वाक्येषु पश्यन्तु, वैश्वानरं द्वादश कपालं निर्वपेत् इदं वाक्यं विधायक वाक्यम्। अत्र संशयः नास्ति, इदं पूर्वमेव अस्माभिः ज्ञातव्यम्। तदनन्तरं यदष्टाकपालो भवति गायत्र्यैवेणं ब्रह्मवर्चसेन पुनाति इति वर्तते किल, तत्र यदष्टाकपालो भवति अग्रे यन्नवकपालस्त्रिवृतैवास्मिन् तेजो दधाति इत्यत्र एतेषां वाक्यानाम् अर्थात् यदष्टाकपालो भवति इत्येतेषां वाक्यानां यागविधायकत्वं वा स्थावकत्वं वा इति संशयः। संशयः गृहीतः वा? गृहीतः। अत्र विचारः क्रियते। अत्र अष्टत्वादि संख्या सामान्यात् पश्यन्तु, अत्र वाक्यार्थः एतावता विचारे न प्रवर्तते। विद्यमानस्य वाक्यस्य अर्थः उच्यते यदष्टाकपालो भवति गायत्र्यैवेणं ब्रह्मवर्चसेन पुनाति इति वर्तते किल, तत्र गायत्र्याः अर्थात् छन्दसः निर्देशः किमर्थः इति प्रश्नः। तदानीं वदति अष्टाकपालः इत्यत्र अष्टत्वसंख्या निर्दिष्टा किल, तत् सजातीयत्वात् गायत्र्याः उल्लेखः क्रियते। कुतः? गायत्री छन्दसि अष्टौ अक्षराणि एव किल वर्तन्ते, अतः तत् सजातीयत्वात् निर्देशः। एवमेव अग्रे पश्यन्तु, यन्नवकपालस्त्रिवृतैवास्मिन् तेजो दधाति त्रिवृत् इत्यस्य निर्देशः क्रियते। तत्र कति अक्षराणि भवन्ति? 9 भवन्ति। एवं यद्दशकपालो विराजैवास्मिन्, विराट् इति छन्दसः निर्देशः, तत्र 10 अक्षराणि भवन्ति इति। एवं रूपेण यादृश इत्युक्ते यत्संख्याक कपालवत् कर्म तत्र निर्दिष्टं तत् सजातीयत्वात् संख्याविषये छन्दसः निर्देशः क्रियते इति वाक्यस्य अर्थ कथनमेव अत्र क्रियते। एतावता विचारे न प्रवृत्तः वर्तते ग्रन्थः। पश्यन्तु, अत्र अष्टत्वादि संख्या सामान्यात् पुरोडाशादीनां गायत्र्यादि रूपत्व कल्पना कृता। इष्टि विधायके वाक्ये या इयं द्वादश संख्या तस्याम् अष्टत्वादि संख्यानाम् अंतर्भावात् ताः संख्याः निमित्तीकृत्य अग्निहोत्र शब्दवत् अष्टाकपालादि शब्दाः कर्मनामधेयानि इत्येकः पक्षः। तत्प्रख्यशास्त्रात् अत्र कर्मनामधेयत्वम् उच्यते।
पूर्वपक्षिणा अत्र अपवादकी संगतिः किल अस्माभिः उक्ता अर्थात् सिद्धान्ते किं भविष्यति अत्र कर्मनामधेयत्वं नास्ति इति भविष्यति पूर्वस्मिन् अधिकरणे कर्मनामधेयत्वं निरूपितं तद् अपवादसंगतिः अत्र अस्ति इति उक्ता चेत् किं भविष्यति सिद्धान्तः अवश्यं तत्र नामधेयत्वं नास्ति इति भविष्यति अतः प्रथमपूर्वपक्षिणा किम् उच्यते इत्युक्ते वैश्वानरं द्वादशकपालं निर्वपति इति वाक्येन द्वादशकपाल पुरोडाश द्रव्य यागः विहितः किल तस्यैव नामधेयम् इदम् किमिति अष्टाकपालः इति नामधेयम् तत् कथं भवति इति चेत् तत् प्रापकं शास्त्रं वर्तते किं तत् शास्त्रम् इत्युक्ते इदमेव कथं प्राप्तिः इति पश्यन्तु पूर्वपक्षी कथं प्राप्तिं बोधयति इत्युक्ते अत्र इष्टिविधायके वाक्ये या इयं द्वादश संख्या तस्यां पश्यन्तु अत्र किं कर्म विधीयते वैश्वानरं द्वादशकपालम् इत्यत्र द्वादशकपालपुरोडाशद्रव्यक यागः विधीयते किल द्वादश संख्यायाम् एताः संख्याः इत्युक्ते नवत्वं वा दशत्वं वा एवं रूपेण ये याः संख्याः निर्दिष्टाः ताः अन्तर्भवन्ति किल शते अवश्यं 50 संख्या भवत्येव अर्थः गृहीतः वा गृहीतः तर्हि अष्टादीनां संख्यानां प्राप्तिः अस्ति तादृश प्राप्तिमादाय कर्मनामधेयमिदम् इति वदति पश्यन्तु इष्टिविधायके वाक्ये या इयं द्वादश संख्या तस्याम् अष्टत्वादि संख्यानाम् अन्तर्भावात् ताः संख्याः निमित्तीकृत्य अग्निहोत्र शब्दवत् अष्टाकपालादि शब्दाः कर्मनामधेयानि इत्येकः पक्षः सम्यक् अर्थः गृहीतः वा नामधेयत्वं कथं प्रतिपादितम् कर्मनामधेयம்னு வச்சுட்டா இப்போ அஷ்டா கபாலாதி குண விஷயம் சொல்லல அப்படின்னு சொல்ல வராங்க एवं गुणविधायकत्वं नास्ति नामधेयत्वम् इत्येव प्रथमः पूर्वपक्षः द्वितीयः पूर्वपक्षः अपि तथैव वदति परन्तु युक्तिः अन्या भवति पश्यन्तु न अत्र द्वादशकपालशब्दः संख्यापरः प्रथमपूर्वपक्षे किम् उक्तं द्वादश संख्या प्राप्ता तस्याम् एताः संख्याः अन्तर्भवन्ति इति कृत्वा एतासां संख्यानां प्राप्तिः अस्ति इति निरूपितम् वस्तुगत्या अत्र द्वादशकपालम् इति शब्दः वर्तते किल तत्र द्वादश संख्या न प्राप्ता कुतः द्वादश पदं संख्यां न बोधयति द्वादश संख्या कपाल द्रव्यं बोधयति न संख्यां साक्षात् बोधयति अर्थः गृहीतः वा द्वादशकपाल शब्दः संख्यापरः न अत्र किन्तु पुरोडाशद्रव्यपरः द्वादशसु कपालेषु संस्कृतः पुरोडाशः इत्यर्थः द्वादशकपाल शब्दस्य अर्थः न संख्या किन्तु द्वादशसु कपालेषु किं संस्कृतः इत्युक्ते श्रपणं क्रियते किल तादृशश्रपणेन संस्कृतः पुरोडाशः एव द्वादश कपालशब्देन उच्यते न तु संख्या तर्हि संख्यायाः प्राप्तिर्नास्ति तदादाय प्राप्तिः अस्ति इति कृत्वा तत्प्रख्यशास्त्रेण कर्मनामधेयत्वं वक्तुं न शक्यते इत्यागतम् अत एव प्रथमः पूर्वपक्षः अधुना अस्वारस्यात् त्यक्तः पश्यन्तु द्वादशसु कपालेषु संस्कृतः इति व्युत्पत्तेः एवं अष्टाकपालादि शब्दाः अपि न कपालबोध संख्याबोधकाः किन्तु द्रव्य पुरोडाशबोधकाः इत्यर्थः तथा सति द्रव्यस्य द्रव्यान्तरे अनन्तर्भावात् नामधेयस्य निमित्तं नास्ति इति चेत् एतावत्पर्यन्तं पूर्वपक्षस्य प्रथमपूर्वपक्षस्य खण्डनं द्वितीयपूर्वपक्षः अधुना उच्यते एवं तर्हि पुरोडाशद्रव्यरूपः गुणः विधीयताम् इत्युक्ते यथा वा तत्र द्वादशकपाल
द्वादश कपाले संस्कृतः पुरोडाशः विधीयते प्रथमवाक्ये तद्वदेव अग्रिमवाक्येषु तावत् संख्याक कपाले संस्कृतं यद्द्रव्यं तद्विधीयते इत्यस्तु इति। एवं तर्हि पुरोडाश द्रव्यरूपः गुणः विधीयताम् न च उत्पत्तिशिष्ट द्वादश कपाल पुरोडाश अवरुद्धत्वात् अष्टाकपालादेः अनवकाशः इति वाच्यम्। अस्मिन् पूर्वपक्षे नामधेयत्वं न अंगीक्रियते, गुणविधातकत्वम् अंगीक्रियते। प्रथमपूर्वपक्षे नामधेयत्वम् उक्तम्, अत एव प्रथमपूर्वपक्षस्यैव पूर्वाधिकरणेन सह आपवादिकी संगतिः, द्वितीयपूर्वपक्षस्य पूर्वाधिकरणे विद्यमान पूर्वपक्षेण सह दृष्टान्त संगतिः। अर्थः अवगतः वा? अत्र पूर्वपक्ष भेदः वर्तते। प्रथमपूर्वपक्षः अन्यादृशः, द्वितीयः पूर्वपक्षः अन्यादृशः। प्रथमपूर्वपक्षे नामधेयत्वम् उक्तम्, द्वितीयपूर्वपक्षे अष्टाकपालादि शब्दानां गुणविधातकत्वम् उच्यते। भेदः सम्यक् गृहीतः वा अधुना? गृहीतः। संगतिः अपि भिद्यते। प्रथमपूर्वपक्षे तु आपवादिकी संगतिः, द्वितीयपूर्वपक्षे तु दृष्टान्त संगतिः। एवं तर्हि पुरोडाशद्रव्यरूपः गुणः विधीयताम्। तदानीं प्रश्नः भवेत्, उत्पत्तिशिष्ट द्वादश कपाल पुरोडाशः वर्तते किल, ततः परं कथम् अष्टाकपालानाम् इत्युक्ते अष्टाकपाल शब्देन उच्यमान द्रव्यस्य तत्र अन्वयः उत्पन्नशिष्टस्य अस्य अष्टाकपालादीनां दुर्बलत्वात् इति प्रश्नः। न च उत्पत्तिशिष्ट द्वादश कपाल पुरोडाश अवरुद्धत्वात् अष्टाकपालादेः अनवकाशः इति वाच्यम्। तदानीम् उच्यते ब्रह्मवर्चसादि फलाय तद्विद्युपपत्तेः। अत्र द्रव्यान्तरं विधीयते इत्युक्ते उत्पत्तिशिष्टद्रव्यं बाधित्वा द्रव्यान्तरं विधीयते इति न, विकल्पेन विधीयते इत्यपि न। तर्हि कथं? यथा वा अस्माभिः दध्ना जुहोति इत्यत्र दधि द्रव्यम् अग्निहोत्रोद्देशेन विहितं, ततः परं दधि इत्यपि मास्तु। एवं चिन्तयतु, पयसा जुहोति इत्यपि वर्तते किल, पयसा जुहोति इत्यनेन अग्निहोत्रोद्देशेन द्रव्यं किञ्चित् विहितं, तदनन्तरं दध्ना इन्द्रियकामस्य जुहुयादित्यनेन वाक्येन इन्द्रियरूपफलोद्देशेन अग्निहोत्रम् आश्रित्य दधि विधीयते, फलाय गुणविधिः। तावता पयसः बाधः इति नास्ति, तस्मिन् प्रयोगे पयः न भवति, इन्द्रियकामनावतः प्रयोगे पयः न भवति, दधि भवति इत्येव किल अर्थः उक्तः फलाय गुणविधिस्थले। तद्वत् अत्रापि पश्यन्तु, यदि ब्रह्मवर्चसकामः भवेत् यजमानः, तर्हि तस्य कृते फलाय किं विधीयते? अष्टाकपालपुरोडाशः विधीयते। एवं तेजस्कामः चेत् नवकपालपुरोडाशः विधीयते इत्येवं रूपेण फलाय गुणविधिः भवतु एतेषु वाक्येषु इति द्वितीयः पूर्वपक्षः। अयं पूर्वपक्षः सम्यक् गृहीतः वा? गृहीतः। सम्यक्। अहम् एकवारं वाक्यं अवरुद्ध्य इति शब्दस्य अवरुद्ध्य इति शब्दस्य प्राप्ति न च उत्पत्तिशिष्ट द्वादश कपाल पुरोडाशावरुद्धत्वात् अष्टाकपालादेः अनवकाशः इति वाच्यम् इति न च वाच्यम्। कुतः? ब्रह्मवर्चसादि फलाय तद्विद्युपपत्तेः इति अपरः पक्षः, द्वितीयः पूर्वपक्षः। अत्यन्तं विरोधः वर्तते, विभिन्नः विषयः वर्तते। प्रथमपूर्वपक्षे तु नामधेयत्वं, मया किम् उक्तं, द्वितीयपूर्वपक्षेपि स एव विषयः भवति, युक्त्यन्तरमुच्यते इति। तथा नास्ति, भिन्नः एव विषयः अत्र उक्तः। द्वितीयः पूर्वपक्षः अन्यः एव। अधुना इदं द्वयमपि खण्डयित्वा स्तुतिपरत्वं सिद्धान्तेन उच्यते। पश्यन्तु, अयमपि अनुपपन्नः, अयमपि पूर्वपक्षः न अनुपपन्नः। अधुना किमर्थम् अयमपि इत्यारभ्यते इत्युक्ते प्रथमपूर्वपक्षस्य खण्डनं सिद्धान्तिना कर्तव्यमिति नास्ति। कुतः? द्वितीयपूर्वपक्षिणा एव तत् खण्डितं,
इदं न संगच्छते कथमपि संख्यायाः प्राप्तिर्नास्ति कुतः द्वादशकपाल शब्देन संख्या नोच्यते तादृश द्वादश संख्याक कपालेषु श्रपितं यद्द्रव्यं तदेव उच्यते अतः संख्यायाः प्राप्तिरेव नास्ति इति तेनैव खण्डितम् अतः प्रथमपूर्वपक्षस्य खण्डनं सिद्धान्तिना कर्तव्यमिति अवसरः नास्ति अतएव द्वितीयपक्षस्य खण्डनं क्रियते तावता अलं सर्वं खण्डितं भवति अतएव आरम्भः एवमस्ति अयमपि अनुपपन्नः अयमपि द्वितीयः पूर्वपक्षः न उपपन्नः इत्यर्थः कुतः बहूनां गुणानां विधौ वाक्यभेदापत्तेः पश्यन्तु अत्र फलम् अनन्तरम् अष्टाकपालद्रव्यम् एवं रूपेण बहु विधीयते वाक्यभेदापत्तेः न च भिन्नान्येव एतानि वाक्यानि इति वाच्यं किञ्च पश्यन्तु कथञ्चित् अस्माभिः वक्तुं शक्यते फलाय गुणविधिः चेत् तत्र एवमपि विधानं शक्यते किल दध्ना इन्द्रियकामस्य जुह्यात् इत्यत्र फलसम्बन्धः अपि नूतनः एवं दधिद्रव्यमपि नूतनं विधीयते तर्हि फलाय गुणविधिस्थले एवं कर्तुं शक्यते किल इति चेत् तदानीं सिद्धान्ति वदति तादृशस्थले वक्तुं शक्यते अत्र तु फलाय गुणविधिः न सम्भवति कुतः इदं भिन्नं वाक्यमेव नास्ति एकवाक्यता वर्तते अर्थात् पश्यन्तु वैश्वानरं द्वादशकपालं निर्वपेत् इत्यारभ्य अस्य समाप्तिः कुत्र भवति इत्युक्ते यस्मिन् जातये एताम् इष्टिं निर्वपेत् इति वर्तते किल एताम् इष्टिम् इत्यत्र एतत् शब्दः वर्तते एतत् शब्देन किं परामृश्यते का इष्टिः परामृश्यते एका एव इष्टिः का इष्टिः वैश्वानरं द्वादशकपाल निर्वपेत् इत्यत्र विहिता या इष्टिः सा एव परामृश्यते तर्हि उपक्रम उपसंहारे एका एव इष्टिः उपस्थिता वर्तते तर्हि मध्ये विद्यमानानि वाक्यानि भिन्नानि वाक्यानि इति वक्तुं न शक्यते यदि भिन्नानि वाक्यानि तदानीं फलाय गुणविधिः इति कथञ्चित् निरूपयितुं शक्यते परन्तु अत्र एकवाक्यता वर्तते समग्रम् एकं वाक्यम् एकार्थप्रतिपादकत्वं वर्तते अतः अष्टाकपालादिवाक्यानां भिन्नवाक्यत्वं नास्ति अत एव अत्र फलाय गुणविधिः विधीयते भिन्नं भिन्नं किञ्चित् विधीयते कर्मणा भिन्नं भिन्नं विधीयते फलाय गुणः इति वक्तुं नैव शक्यते इति कथयति सिद्धान्ति अयम् अभिप्रायः गृहीतः वा किमर्थं फलाय गुणविधिः अत्र वक्तुं न शक्यते इति किं कारणं तत्र भिन्नं भिन्नं वाक्यं नास्ति इति एकवाक्यता अस्ति इति इदमेव कारणं तदेव कथयिष्यति पश्यन्तु न च भिन्नान्येव एतानि वाक्यानि इति वाच्यं पूर्वपक्षिणा त्वया एवं न प्रष्टव्यं कुतः वैश्वानरं द्वादशकपालं निर्वपेत् इति विहितस्य यस्मिन् जातयेताम् इत्युपसंहारेण वाक्यैकवाक्यत्व अवगमात् तस्मात् अंशैः अष्टाकपालादिभिः अंशी द्वादशकपालः स्तूयते अत्र अंशः अंशी इति पदद्वयं प्रयुक्तम् अवयवः अवयवी इतिवत् पश्यन्तु द्वादशकपालः अंशी तत्र अन्ये कपालाः एकादश दश दशमहाकपालः नवमहाकपालः एवं अष्टमः एवं रूपेण ये कपालाः वर्तन्ते ते सर्वेपि अवयवाः तर्हि अवयविनः स्तुतिं कुर्वन्ति एते अवयवाः सम्यक् अर्थः गृहीतः वा गृहीतः अस्माभिः किञ्चित् लौकिक उदाहरणमपि द्रष्टुं शक्यते अधुना विद्यमान टीम मध्ये किं सम्यक् अस्ति इति कञ्चित् पृच्छामश्चेत् सः झटिति एकं टीम वदति उक्त्वा अग्रे किं कथयिष्यति तत्र पश्यन्तु किञ्चित् नाम निर्दिश्य सः वर्तते अयं वर्तते इति टीम मध्ये विद्यमानानां प्राशस्त्यं बोधयति उदाहरणतया क्रिकेट इति पश्यामश्चेत् सचिन् तेण्डुल्कर् अस्ति
सः सम्यक् क्रीडति, अन्यः कश्चन अस्ति इति क्रमेण नामानि वदति। किमर्थं तथा वदति? सर्वं सम्भूय तस्य सङ्घस्य प्राशस्त्यं बोधयितुं। तर्हि सङ्घस्य प्राशस्त्यं बोधयितुम् अवयवानां प्राशस्त्यं सः कथयति। तेन कस्य प्राशस्त्यम् अवगम्यते इत्युक्ते सङ्घस्य। एवम् अस्माभिः बहुत्र दृष्टं स्यात्। तद्वदेव अत्रापि द्वादशकपालः तु अवयवी, अंशी। तत्र अंशाः भवन्ति एते कपालाः। एतेषाम् अष्टाकपालस्यैव एतादृशमाहात्म्यं वर्तते, तेन ब्रह्मवर्चसफलं भवति। नवकपालस्यैव एतादृशं प्राशस्त्यं वर्तते, तेन तेजस्वित्वं सम्पाद्यते चेत् द्वादशकपालस्य कीदृशं माहात्म्यं भवति वक्तव्यं वा इत्यर्थः इति स्तुतिः। पश्यन्तु, तस्मात् अंशैः अष्टाकपालादिभिः अंशी द्वादशकपालः स्तूयते। एतावता अत्र सिद्धान्तः उक्तः। श्लोकाः पठ्यन्ते। यद्वादशकपालेष्टेः वैश्वानर्याः अनन्तरं द्वादशकपाल वैश्वानरिष्टेः अनन्तरं श्रुतम् अष्टाकपालादि तद्गुणः नाम वा स्तुतिः। गुणः गुणविधानं वा नाम वा स्तुतिर्वा इति संशयाः। तत्र नाम इति प्रथमः पूर्वपक्षः, गुणः विधीयते इति द्वितीयः पूर्वपक्षः, स्तुतिः इति सिद्धान्तः। अन्तर्भावात् अष्टतादेः नाम स्यादग्निहोत्रवत् प्रथमः पूर्वपक्षः। द्रव्यं द्रव्यान्तरे नो चेत् गुणस्तरिः फले त्वसौ। गुणः विधीयते। अत्र द्रव्य अष्टाकपालशब्देन द्रव्यमेव उच्यते इति कृत्वा द्रव्यविधानं न संभवति। पुनः उत्पत्तिशिष्ट उत्पन्नशिष्टयोः वैपरीत्यात् अर्थात् प्राबल्य दौर्बल्यात् सत्वात् इति कृत्वा अत्र किं विधीयते? फलाय गुणविधिः इति। गुणस्तरिः फले त्वसौ तस्य खण्डनं क्रियते। वाक्यैक्यम् उपसंहारात् विस्पष्टं तत्तु बाध्यते। फलाय गुणविधिः न संभवति। कुतः? उपक्रम उपसंहारयोः ऐक्यात् एकवाक्यतायाः वर्तमानत्वात्। नानागुणविधौ तस्मात् नानागुणविधौ एतादृशक्लेशः वाक्यभेदः एकवाक्यतायाः भङ्गः भवति। तस्मात् अंशद्वारा अंशिस्तुतिः। अवयवद्वारा संघस्तुतिः यथा भवति तद्वत् अंशद्वारा अंशिस्तुतिः अत्र अङ्गीक्रियते इति भाट्टमतानुसारेण इदम् अधिकरणं रचितम्। अत्र गुरुमतमाः अगुणत्वात् अनामत्वात् अमन्त्रत्वात् अनन्वये अष्टत्वाद्य प्रमाणं चेत् न अर्थवादतयान्वयात्। अत्र वैश्वानरं द्वादशकपाल निर्वपेत् इत्यत्र द्वादशकपाल शब्दस्य नामत्वमपि न सिद्ध्यति, एवं गुणविधित्वमपि न सिद्ध्यति, एवं मन्त्रत्वमपि नास्ति। अतः कथञ्चिदपि अस्य प्रामाण्यं न सिद्ध्यति इति पूर्वपक्षः। तथा नास्ति। अष्टत्वादि अप्रमाणम् इति चेत् न अर्थवादतया अन्वयात् स्तुत्यर्थम् इदं वाक्यम् एतानि वाक्यानि इति एतेषां प्रामाण्यं वर्तते इति सिद्धान्तः। उक्तरीत्या गुणत्वं नामत्वं च न संभवति। अत्र अधिकः अपि प्रश्नः पृष्टः। अर्थात् मन्त्रत्वं भवतु इति तदपि न संभवति इति उच्यते। कुतः? उत्तमपुरुष आमन्त्रणाद्यभावात्। उत्तमपुरुषः भवेत् इत्युक्ते गृह्णामि ते सुप्रजास्त्वाय एतद् गृह्णामि इति वर्तते किल, तथा भवेत्। मन्त्रः चेत् तद् नास्ति। आमन्त्रणं कदाचित् इदं कुरु एवं करोमि इति अनुमतिर्वा, तथा आमन्त्रणं भवेत्, तदपि नास्ति। उत्तमपुरुष आमन्त्रणादि अभावात् न मन्त्रत्वम्। अतः अष्टाकपालादीनाम् अनन्वयात् कथञ्चिदपि विधौ अनन्वयात् अप्रामाण्यं वाक्यस्य
इति चेत् नैवं स्थावकत्वेन अन्वयस्य उक्तत्वात् प्रामाण्यं वर्तते इत्यभिप्रायः। एतावता इदम् अधिकरणम् अत्र समाप्यते। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे